वपुरगणैः सर्वविद्यानामीशान ईश्वरानामधीश्वरः सर्वार्थः सर्वधातुष्टः सर्वशास्त्रार्थसम्मतः सर्वज्ञः सर्वदस्थानः सर्वेशः समरप्रियः जनार्दनो जगत्स्वामी जन्मकर्मनिवारकः मोचको मोहविच्छेत्ता मोदनीयो महाप्रभुः युक्तकेशो विविशदो विश्वक्सेनो विशोधकः सहस्राक्षः सहस्राङ्घ्रिः सहस्रवदनाम्बुजः सहस्राक्षार्चितः सम्राट् सम्भ्राता सम्पदालयः बभ्रुर्बहुविधातारो बलप्रमथनो बली मनोभर्ता मनोगम्यो मननैकपरायणः उदासीन उपद्रष्टा मौनगम्यो मुनीश्वरः अमानी मदनो मन्युरमानो मानदो मनुः यशस्वी यजमानात्मा यज्ञभुग्यजनप्रियः मेढुष्टमो मृगधरो मृकण्डुतनयप्रियः पुरुहूतः पुरद्देशी पुरत्रजविहारवान्